लोकवीरं महापूज्यं सर्वरक्षाकरं विभुं पार्वती हृदयानन्दं शास्तारं प्रणमाम्यहम्। विप्रपूज्यं विश्ववन्धं विष्णुशम्भोः प्रियं सुतं क्षिप्रप्रसादनिरतं शास्तारं प्रणमाम्यहम्। मत्तमातङ्गगमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम्। अस्मत्कुलेश्वरं देवम् अस्मच्छत्रुविनाशनम् अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहम्। पाण्डेशवंशतिलकं केरले केलिविग्रहम् आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम्। पञ्चरत्नाख्यमेतद्यो नित्यं शुद्धः पठेन्नरः तस्य प्रसन्नो भगवान् शास्ता वसति मानसे इति श्री शास्ता पंचरत्नम्। अधः शास्ता नमस्कार श्लोकाः। त्रयम्बकापुराधीशं गणाधिपसमन्वितं गजारूढमहं वन्दे शास्तारं प्रणमाम्यहम्। शिववीर्यसमद्भूतं श्रीनिवासतनुद्भवं शिखिवाहानुजं वन्दे शास्तारं प्रणमाम्यहम्। यस्य धनन्तरिन्माता पिता देवो महेश्वरः तं शास्तारमहं वन्दे महारोगनिवारणम्। भूतनाथ सदानन्द सर्वभूतदयापर रक्ष रक्ष महाबाहो शास्त्रे तुभ्यं नमो नमः।